रागस्वरूपपाषाढ्या क्रोधाकाराङ्कुशोज्ज्वला। मनोरूपेक्षुकोदण्ड पञ्चतन्मात्रसायका। निजारुणप्रभापूरमज्जद्ब्रह्माण्डमण्डला। चम्पकाशोकपुन्नाग सौगन्धिकलसत्कचा। कुरुविन्दमणिश्रेणी कनत्कोटीरमण्डिता। अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता। मुखचन्द्रकलङ्काभमृगनाभिविशेषका। वदनस्मरमाङ्गल्यगृहतोरणचिल्लिका। वक्त्रलक्ष्मीपरीवाह चलन्मीनाभलोचना। नवचम्पकपुष्पाभनासा दण्डविराजिता। ताराकान्तितिरस्कारिनासाभरणभासुरा। कदम्बमञ्जरी क्लृप्तकर्णपूरमनोहरा।